विपञ्च्या गायन्ती विविधमपदानं पशुपते त्वयारब्धे वक्तुं साधुवचने। त्वदीयैर्माधुर्यैः अपलक्ततन्त्री कल निजाम् वीणां वाणी निचूलयति चोलेन निभृतम् कराग्रेण स्पृष्टं तुहि न गिरिणा वत्सलतया गिरीसेन उदस्तं। मुहुः आधार पाना कुलतया करग्राह्यम सिम्भोः मुखमुकुरवृंतं गिरीसुते कथं कारणं ब्रूमह तव चुबुकं औपम्य भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनालश्रियं इयं स्वतः श्वेताकाला गुरुबहुलजम्बालमलिना ृणालीलालित्यं वहति यदधोहारलतिका गलेरेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्धप्रगुणगुणसङ्ख्या प्रतिभुवः विराजं ते नानाविधमधुरराग आकरभुवायाणां ग्रामाणां स्थितिनियमसीमानयिबते मृणालीमृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभव भव स्तौति वदनैः न केभ्यः सन्त्रस्यन् अन्धकरिपोः चतुर्णां शीर्षाणां समम् अभयहस्तार्पणधिया श्रीमात्रे नमः